ওম নমো ভগবতে রামকৃষ্ণায় শ্রী শ্রী দুর্গাপূজা আসছে আমরা জন্য এখন শ্রী শ্রী দুর্গার ধ্যান মন্ত্র পাঠ করছি ওম জটা জুট সময়ুক্ত लोचनत्रयसंयुक्तां पूर्णेन्दुसदृशाननाम् अतसिपुष्पवर्णाभां सुप्रतिष्ठां सुलोचनां नवजौवनसम्पन्नां सर्वाभरणभूषितां सुचारुदर्शनां तद्वद पीनोन्नतपयोधराम् त्रिभङ्गस्थानसंस्थानां महिषासुरमर्दिनीं मृणालायतसंस्पर्शदशबाहूसमन्वितां त्रिशूलां दक्षिणे ध्येयं खड्गं चक्रं क्रमाधतः तीक्ष्णवाणं तथा शक्तिं दक्षिणेषु विचिन्तयेत् खेटकं पूर्णचापञ्चपाशमङ्कुशमेव च घण्टां वा परशुं वा पीवामतः सन्निवेशयेत् अधस्थानमहिषं तद्वा विशिरस्कं प्रदर्शयेत् शिरोच्छेदोद्भवं तद्वद् दानवं खड्गपानिनं हृदिशूलेन निर्भिन्नं नीर्यतन्त्राविभूषितं रक्तारक्तीकृताङ्गं च वेष्टितं नागपाशेन भ्रुकुटेभीषणाननं सपाशवामहस्तेन धृतकेशञ्च दूर्गया ममरुधिरवक्त्रं च देव्या सिंहं प्रदर्शयत् देव्यास्तु दक्षिणां पादं समं सिंहोपरि स्थितं किञ्चिदूर्ध्वं तथा वाममङ्गुष्ठं महिषोपरि स्तूयमानञ्च तद्रूपामरैसन्निवेशयेत् प्रसन्नवदनां देवीं उग्रचण्डा उग्रचण्डाप्रचण्डा च चण्डोग्रा चण्डनायिका चण्डा चण्डवती चैव चण्डरूपातिचण्डिका अष्टाभिशक्तिभिस्ताभि सततं परिवेष्टिताम् चिन्तये जगतां धात्रीं धर्मकामार्थमोक्षदाम् ॐ शान्ति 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 हरें तस्सत् श्रीरामकृष्णार्पणमस्तु